न भूता न भविष्यति। सभा सरस्वती नमः। महान् सन्तोषः तेलंगाणा प्रान्ते विद्यमानाः अधिकतया महिलाः सन्ति। महिलाशक्तिः अस्ति अत्र राजते। केचन पुरुषाः सन्ति, परन्तु आगामिकाले स्वप्नः इति न पुरतः दृश्यते। अवश्यं बालकेन्द्राणां चालनं भविष्यति। प्रत्येकं जनपदे अपि बालकेन्द्राणि भवन्ति। सामान्यतः वयं भारतस्य विषये यदि भाषणं कुर्मः अधिकसमयं न स्वीकरोमि, 10-15 निमेषेषु समापयामि। बालकेन्द्रमिति अस्ति। वस्तुतः किं बालकेन्द्रमिति कथनेन मम किञ्चित् एतत् आगच्छति। यदा वयं भाषणं कुर्मः स्वातन्त्र्यार्थं महात्मा गान्धी इति वदामः, दादाभाई नवरोजी, गोपालकृष्ण गोखले, लाला लजपत राय, बिपिन चन्द्र पाल्, बाल गंगाधर तिलक, एवं ज्येष्ठानां नामानि एव अधिकतया वदन्तः स्मः। अस्माकम् इतिहासः, अस्माकं देशः, अस्माकं धर्मः, अस्माकं संस्कृतिः इदानीमपि विश्वव्याप्तमस्ति। वयं विश्वगुरुस्थाने स्मः। भारतमाता रत्नखचितसिंहासने विराजमान विश्वस्य मार्गदर्शनं करोति इत्यस्य कारणं नैके बालाः अपि सन्ति। कानिचन उदाहरणानि भवतां पुरतः स्थापयामि। उत्तानपादः इति राजा, पत्नी द्वयं, सुनीतिः सुरुचिः। सुनीतेः पुत्रः ध्रुवः, सुरुचेः पुत्रः उत्तमः, समानवयस्कौ, 5 वर्षीयौ। एकवारं राजा उपविशति, तस्य अंके उत्तमः అంటే రెండో భార్యకు కుమారుడు సహ ఉపవిశన్ భవతి। తదనీమేవ జ్యేష్ఠపత్న్యాः సునీतेः పుత్రः ధ్రువः अपि आगच्छति, अग्रे आगच्छति। ओ अनुजः पितुः अंके उपविष्टवान्, अहमपि गच्छामि इति आशा भवति। यदा अग्रे आगत्य पितुः समीपम् आगन्तुम् उद्युक्तः भवति, तदानीं समाता सुरुचि या अस्ति सा सपदि ध्रुवम् आकृष्य क्षिपति। रे भवान् राजपुत्रः एव, परन्तु मम गर्भे जन्म न प्राप्तवान्, अतः राजपुत्रः चेदपि मम पुत्रः नास्ति इति कारणेन भवतः अर्हता नास्ति, गच्छतु। यदि भवान् राज्ञः महाराजस्य अंके उपवेष्टुमिच्छति, सिंहासनम् अधिवेष्टुमिच्छति, बालस्य वयः किं 5 वर्षाणि। पुनः भवान् तपः कृत्वा पुनः अग्रिमजन्मनि मम गर्भे जन्म प्राप्नोतु, आगच्छतु इति वदति। पितरं पश्यति, पिता किमपि न वदति, तस्य तु प्रेम अत्र अस्ति, सा किं वदति इति। अतः सः मौनं तिष्ठति। सा अनन्तरं ध्रुवः गृहं प्रति गच्छति। माता रुदन्ती वदति, अस्तु भवान् गच्छतु, श्रीहरेः स्मरणं करोतु, विष्णुं दिश्य तपः करोतु इति प्रेषयति। तपः कुत्र करणीयः? मणिकोण्ड संस्कृतभारती कार्यालये नास्ति, पूर्वम् अरण्यमासीत्, तद्वत् अरण्यं गत्वा करणीयं, निर्जनारण्यं, घोरारण्यं। 5 वर्षीयः बालः गच्छन्नासीत्। नारदः, कुत्र रे बालः, किं कुत्र गच्छति? तर्हि सः सर्वं यथावत् वदति। तर्हि ओं नमो भगवते वासुदेवाय इति मन्त्रम् उपदिश्य गच्छतु, भवान् तपः करोतु इति वदति। 5 वर्षीय बालः निर्जनारण्ये, महारण्ये, घोरारण्ये महाविष्णुमुद्दिश्य 7 दिनानि अहोरात्रं तपः करोति। श्रीमहाविष्णुः प्रत्यक्षीभूय तस्य कियत् स्थानं दत्तवान्, कीदृशं स्थानं दत्तवान्। इदानीं भवान् राज्यं गच्छतु, विवाहः भवतु, सिंहासनम् अधिरुह्य भवान् राज्यपरिपालनं करोतु, अनन्तरं भवान् मम स्थानं प्राप्स्यति। तत्र महाभारते सर्वं लिखति श्लोकद्वये कीदृशं स्थानमिति। सप्तर्षिमण्डले उपरि भवति स्थिरस्थानम्, आयति विशालप्रदेशं, सर्वं विवरणसहितं भवति। ध्रुवनक्षत्रमिति वदामः, सः ध्रुवः अस्माकं भारतीयः, तस्य वंशजाः वयं। पुत्रास्त्रे श्रीहरिः सर्वदा श्रीहरेः नामस्मरणं करोति। ओं नमो हिरण्यकशिपाय इति अहं सर्वत्र वदामि, सर्वे वदन्ति भवान् मम पुत्रः, तथा दुष्टः। ओं नमो श्रीहरि श्रीहरि इति वदति, पुत्रः अस्ति इति वदति। लघुबालकः, 6-7 वर्षीयः बालकः स पितुः अन्तरङ्गे विद्यमान दुष्टं
मनः यत् अस्ति अथवा क्रौर्यं यत् अस्ति तत् निवारयितुं प्रयत्नं करोति। अत्र तत्र सर्वत्र इति नास्ति, सर्वत्र अस्ति। अन्ततो गत्वा सः बहुविधशिक्षां ददाति। सर्पदंशः भवति, गजपादैः नोदनं भवति, अनन्तरं पर्वतात् क्षेपणं भवति, किमपि वा भवतु श्रीहरिनामस्मरणमेव। अन्ततो गत्वा स्तम्भे अस्ति वा? आम् अस्ति। अस्मिन् स्तम्भे? आम् अस्ति। तर्हि गदां स्वीकृत्य सः स्तम्भस्य छेदनं करोति, घटनं करोति। तदानीं नरसिंहावतारे विष्णुः आगत्य तस्य हिरण्यकशिपः तस्य मारणं करोति। तादृश प्रह्लादः तस्य किं केवलं स्वपितुः मनसि अन्तरङ्गे विद्यमान क्रूरत्वं नाशयितुं प्रयत्नं कृतवान् भक्तप्रह्लादः अभवत्। 12 भागवतोत्तमेषु अन्यतमः आसीत्। कश्चन राजा अस्ति, यागादिकं कृत्वा अनन्तरं दानं करोति स्म। कथं दानं करोति स्म? केषुचित् दिनेषु एव मरणं प्राप्स्यते। इदानीम् एकं बिन्दुमपि क्षीरं न ददाति। तादृशः गावः सन्ति, धेनवः सन्ति, तादृश्यः तेषां दानं करोति। दुःखमस्ति। दानं कथं करणीयं? श्रद्धया देयम्, अश्रद्धया देयं, श्रिया देयं, क्रिया देयं, धिया देयं, संविदा देयम् इति वक्तुं खलु। मम पिता एवं किमर्थं करोति? सः अपि दुष्टः इति न, परन्तु सः अपि अनुचितं कार्यं करोति। अतः लघुबालकः, चतुर्वर्षीयः बालकः कः गत्वा पितरं वदति, मां कस्मै ददाति इति पृच्छति। गच्छति रे इति वदति। लघुबालकः कोपः गच्छति, गच्छति गच्छति इति वदति। द्विवारं पृच्छति। तृतीयवारं यदा पृच्छति कोपः आगच्छति, भवन्तं यमाय दत्तवान्, यमाय ददामि, गच्छ इति वदति। तर्हि पितुः आदेशः, पितुः आदेशः कः? यमाय दानं दत्तवान्। तर्हि एषः गच्छति। बालकः कुत्र गच्छति? यमलोकं गच्छति। सर्वैरपि तत्र गन्तव्यं प्रेजेण्ट्। तदनन्तरं तत्र निर्णयः भवति। पश्यन्तु मित्राणि, मध्ये अहं स्थगयामि। तत्र निर्णयः भवति, भवान् कः? वयम् एवं तिष्ठामः, प्रयोजनं नास्ति। भवान् कः? कुतः आगतवान्? अहं रमणमूर्तिः, आन्ध्रप्रदेशतः आगतवान्, विजयवाटिकातः आगतवान्। ओ उत्तमं, संस्कृतेन सम्भाषणं। कारणं तत्र सर्वलोके सर्वेपि देवाः देवभाषा इति वदामः। तर्हि तां भाषाम् अवगत्य अहं संस्कृतेन समाधानं ददामि। एषः उत्तमः, स्वर्गलोकं प्रेषयतु। तदर्थम्